श्री गुरुचरणारविन्दाभ्यां नमो नमः। श्रीरामचन्द्रपरब्रह्मणे नमो नमः। चूडामणीकृतविधुः बलैः कृतवासुकिः भवो भवतु भव्याय लीलाताण्डवपण्डितः। साधनवेदनप्रकरणं समाप्तमासीत्। तदनन्तरं ग्रन्थकारः द्रव्यनिरूपणे प्रथमं पृथिवीनिरूपणं कृतम्। पृथिवी एतत् सङ्ग्रहरूपेण एवं सिंहावलोकनरूपेण अत्र कृतमस्ति। पृथिवीनिरूपणं तत्परं पश्यामः। पृथिवी नित्या अनित्या इति द्विविधा। नित्या परमाणुरूपा, अनित्या कार्यरूपा। कार्यरूपपृथिव्यामेव शरीरम् इन्द्रियं विषयम् इति भेदेन त्रिविधा, पुनस्त्रिविधा इत्युक्तं खलु। तथा तत्र इन्द्रियं भवति घ्राणं नासिकाग्रवर्ति इत्युक्तं, विषयः मृत्पाषाणादि इत्युक्तं तर्कसङ्ग्रहे। वेणुकादि ब्रह्माण्डपर्यन्तः यत्किञ्चिदपि वर्तते सर्वमपि पृथिव्याः विषयमेव जगति इति। तदा शरीरं किं भवति, योनिजम् अयोनिजम् इति द्विविधं भवति, द्विविधभेदेन वर्तते। योनिजमपि द्विविधभेदेन वर्तते, जरायुजम् अण्डजम्। योनिजं जरायुजम् इत्युक्ते गर्भवासं कृत्वा यः जननं लभते सत् जरायुजम्। अस्मदादीनां शरीरं, पशूनां शरीरं, मृगाणां शरीरं सर्वं वर्तते खलु, तत् जरायुजम्। अण्डजम् इत्युक्ते सर्पादीनां, पक्षिणां तेषां शरीरः अण्डेन जायते। योनिषु अण्डः जायते, अण्डेन जायते इति अण्डजम्। तदपि अयोनिजमेव भवति। अयोनिजं द्विविधं भवति। स्वेदजं स्वेदेन भवति कृमिकीटादयः, ते स्वेदजं कृमिकीटे अयोनिजा भवन्ति। तदेव उद्भिज्जं नाम पृथिवीं भित्त्वा उपरि प्ररोहति खलु, तादृशतरुलतागुल्मादि भवति। पृथिव्यां के गुणाः वर्तन्ते इत्युक्ते रूपं, रसः, गन्धः, स्पर्शः इति चत्वारः वर्तन्ते। रूपं कतिविधम् इत्युक्ते सुप्तनीलपीतरक्तहरितकक्षचित्रभेदात् सप्तविधं रूपं वर्तते पृथिव्यां। रसः मधुर आम्ल लवण कटुकषाय तिक्तभेदात् षड्रसः वर्तते। जले वर्तते वा इत्युक्ते जले तु केवलम् अभास्वरसपूर्वकमेव वर्तते। रसः जले मधुर एव इत्युक्तमेव आसीत् खलु, मधुररसः एव। तत्रापि अस्माभिः उक्तमेव, यदा आम्लखादनानन्तरं यदा उदकं स्वीक्रियते चेत् जले मधुरता प्रतीयते, तदेव जलस्य रसः इति उक्तमासीत्। तदेव गन्धः पृथिव्याम्। अत्र गन्धस्य दैविध्यम् इति वक्तुं न शक्यते, अस्माकं केवलं ज्ञानार्थं यदा अन्यत्र उपाधिभेदेन स्वीक्रियते इति वक्तुं, तदेव अत्रापि सुगन्धः दुर्गन्धः द्वयमपि गन्धः एव। सुगन्धः दुर्गन्धः, सौरभम् असौरभम् इति रूपेण वर्तते। स्पर्शः अनुष्ण शीतपाकः। अनुष्णं स्पर्शः उष्णमपि न भवति, शीतमपि न भवति, अनुष्णः अशीतः, किन्तु पाकेन जायते। अनुष्णशीतस्पर्शः वायवपि वर्तते, तत्र तु पाकजं नास्ति, पृथिव्यामेव पाकः, अतः अनुष्णशीतपाकः। इदानीं पश्यामः, तत्र क्षितिर्गन्धहेतुः नानारूपवती मता इत्युक्ते। तत्र द्रव्येषु मध्ये क्षितिः इत्युक्ते पृथिवी, गन्धहेतुः गन्धसमवायिकारणं। पृथिव्यां गन्धः समवायिकारणेन वर्तते इत्येव खलु वर्तते, समवायत्वं। तदा क्षितिः गन्धहेतुः, गन्धसमवायिकारणत्वम् इति पृथिव्याः लक्षणं वर्तते। नानारूपवती मता, विविधरूपवती, नानारूपवती। नानारूपवती इत्युक्ते किमिति इदानीम् अग्रे ग्रन्थकारः वदत्येव। साधन्यवैधन्यं निरूप्य सम्प्रति प्रत्येकं पृथिव्यादिकं निरूपयति तत्र इति। गन्धहेतुः इति गन्धसमवायिकारणम् इत्यर्थः। अस्माकं पूर्वं पठितं लक्षणं सम्यक् अस्ति खलु, गन्धवत्वं पृथिव्याः लक्षणं। गन्धवत्वम् अतिसुलभम् अस्ति, अति लघुभूतम् अस्ति खलु। तद्विहाय गन्धसमवायिकारणत्वं किमर्थं, तत्र हेतुशब्दं, कारणशब्दं किमर्थं, समवायिकारणत्वम् इति किमर्थं वक्तव्यं भवति इति। यद्यपि
गन्धवत्वमात्रं पृथिव्याः लक्षणम् उचितं, तदेव उचितं, तत्र सन्देहः नास्ति। तथापि पृथिवीत्वजातो प्रमाण उपन्यासाय कारणत्वम् उपनिषत्। तत्र पृथिवीत्वजातिसिद्ध्यर्थं पृथिवीत्वजातिः वर्तते इति सिद्ध्यर्थमेव प्रमाणस्य तस्य प्रमाणहेतोः अत्र हेतुसत्वं कारणत्वम् उपयुक्तं। यथा अस्माभिः दृष्टमेव भवति, अत्रापि समवायसम्बन्धावच्छिन्न गन्धत्वावच्छिन्न कार्यतानिरूपित कारणता तादात्म्यसम्बन्धावच्छिन्न कारणता पृथिवीत्वं वर्तते, तेन पृथिवीत्वजातिः सिद्ध्यते। एवं वर्तते खलु। अतः पृथिवीजातिसिद्ध्यर्थं या या कारणता सा किञ्चित् कर्मावच्छिन्ना इति खलु। अतः तदर्थमेव तत्र गन्धसमवायिकारणत्वम् इति उक्तं। तथा हि पृथिवीत्वं हि गन्धसमवायिकारणतावच्छेदकतया सिद्ध्यति। पृथिवीत्वं कथं सिद्ध्यति? गन्धसमवायिकारणता अवच्छेदकतया सिद्ध्यति। यदि पृथिवीत्वे गन्धः मास्तु किं भवेत् इति उच्यते चेत् तदा न, यतः अन्यथा गन्धत्व अवच्छिन्नस्य आकस्मिकत्व आपत्तिः। आकस्मिकम् इत्युक्ते नेतं न भवति, तत्र किमपि नेतं नास्ति, यत्र कुत्रापि यद् भवेत् तद् भवितुम् अर्हति, आकस्मिकेन भवति। तदेव अत्र गन्धत्व अवच्छिन्नस्य आकस्मिकत्वापत्तेः कदा आत्मनि भवितुम् अर्हति, कदा मनसि भवितुम् अर्हति, कदा आकाशे भवितुम् अर्हति, कदा जले भवितुम् अर्हति। किन्तु गन्धवत्वं तु पृथिव्यामेव दृश्यते, गन्धः पृथिव्यामेव दृश्यते, गन्धः एव पृथिव्याः लक्षणं भवति खलु। अतः तत्र पृथिव्याः निरूपणार्थम् अन्यत्र न गच्छेत् गन्धलक्षणम् इति कारणात् गन्धस्य समवायिकारणता अवच्छेदकतया पृथिवीत्वं सिद्ध्यति। लघुभूतार्थं तत्र पृथिवीत्वमेव जातिरूपेण तत्र स्वीक्रियते इति सर्वत्र अस्माभिः एवमेव स्वीकृतम् आसीत्। न च पाषाणादौ एवमेव पाषाणादौ गन्धाभावात् गन्धवत्वम् अव्याप्तम् इति वाच्यं पूर्वपक्षः वदति इति चिन्तयामः। पाषाणः अस्ति, पाषाणः अपि पृथिवीरूपः एव खलु। पाषाणे गन्धः वर्तते वा? यदि गन्धवत्वं पृथिव्याः लक्षणं स्यात् तदा पाषाणे गन्धः स्यात्, न वर्तते खलु। भवतां लक्षणम् अव्याप्तम् इत्युक्ते न तावद्वाच्यम् इति सिद्धान्तवादी वदति। तत्रापि गन्धसत्त्वात् पाषाणे अपि गन्धः वर्तते। कथं किं मानम् इत्युक्ते अनुपलब्धिस्तु अनुत्कटत्वेनापि उत्पद्यते। यदि गन्धवत्वं न उपलभ्यते, न प्रतीयते, अनुपलब्धिः तत्र कारणं किं भवति? उत्कटत्वं नास्ति, उद्भूतत्वं नास्ति, अनुत्कटत्वं वर्तते, अतः न प्रतीयते। तस्य किं मानम् इति पूर्वपक्षात् पुनः वक्तुं शक्यते खलु। तदावपि कथम् अन्यदा तद् भस्मनि गन्धः उपलभ्यते? यदि पाषाणे गन्धः नास्ति चेत् पाषाणभस्मनि गन्धः कथं वर्तते? पाषाणभस्मनि गन्धः अस्ति चेत् यैः परमाणुभिः तत् गन्धः तत्र पाषाणम् उत्पन्नं, त एव परमाणवः पाषाणभस्मे अपि वर्तते खलु। उभयत्रापि त एव परमाणवः वर्तन्ते, तदा तद्भस्मनि गन्धवत्वं प्रतीयते, उपलभ्यते। पाषाणे न उपलभ्यते। कारणं किं तत्र भवेत्? तत्र तु अनुत्कटत्वम्, उत्कटत्वं नास्ति, उद्भूतरूपत्वं नास्ति इत्येव वक्तव्यम् अस्ति। अन्यथा पाषाणेपि गन्धः वर्तते एव। भस्मनः हि पाषाणध्वंसजन्यत्वात् पाषाण उपादान उपादेयत्वं सिद्ध्यति। भस्मनः हि पाषाणभस्मनः पाषाणध्वंसेन जन्यते खलु पाषाणभस्म। तदा पाषाण उपादान, पाषाणे यत् समवायेन वर्तते उपादानं, तस्य उपादेयत्वं भस्मनः सिद्ध्यति इति। तदेव
अत्र व्याप्तिः किं भवति इति उक्तं यद्द्रव्यध्वंसजन्यं तत् तदुपादान उपादेयम् इति व्याप्तेः इति उक्तं। यत् द्रव्यं यद्भस्म यद्द्रव्यध्वंसजन्यं यत् पाषाणध्वंसजन्यं द्रव्यध्वंसजन्यं तद्भस्म तदुपादान तत्पाषाण उपादान उपादेयकारणं तत् उपादेयं भवति इति व्याप्तिः। तदेव दृष्टान्तमपि अत्र दत्तं। दृष्टं चेत् खण्डपटे महापटध्वंसजन्यं महापटः वर्तते तन्तुभिः वर्तते खलु तन्तुः समवायकारणं भवति पटस्य महापटः वर्तते महापटस्य ध्वंसः स्यात् यदि महापटः खण्डपटः यदि अभूत् इति चिन्तयामः यदि खण्डपटः इत्युक्ते अल्पवत्वं तत्र वर्तते किन्तु महापटे यत् समवायकारणेन तन्तुः वर्तते यत् परमाणवः तन्तुपरमाणवः वर्तन्ते तैव खलु खण्डपटेपि वर्तन्ते महापटध्वंसजन्येन उद्भूतं खलु खण्डपटः तत्र तैव परमाणवः वर्तन्ते। अतः एवं यद्द्रव्यं यत् खण्डपटं यद्द्रव्यध्वंसजन्यं यद् महापटध्वंसजन्यं तत् खण्डपटं तदुपादान तद् महापट उपादान उपादेयं भवति तत्समवायसम्बन्धेन तत्र वर्तते चेत् तस्य उपादेयं भवति एतत् खण्डपटम् इति व्याप्तेः इति। इत्थं च पाषाणपरमाणोः पृथिवीत्वात् पाषाणपरमाणोः पृथिवीत्वं वर्तते इति सिद्धं पाषाणभस्मः। अतः तज्जन्यपाषाणस्यापि पृथिवीत्वं तस् परमाणुरेव खलु सर्वस्य सृष्टिः प्रारम्भं भवति जन्यते खलु पाषाणं अतः पाषाणपरमाणुषु यदि तत्र पृथिवीत्वं वर्तते तज्जन्यपाषाणस्य पाषाणेपि पृथिवीत्वं वर्तते एव तदा तस्यापि गन्धवत्वे बाधकाभावः यदि पृथिवी वर्तते चेत् पाषाणेपि गन्धवत्वं वर्तते एव गन्धवत्वं गन्धः द्वयमपि एकमेव इति अस्माभिः पठितं मधुबन्धात् भावप्रत्ययः प्रकृत्यर्थं गमयति इति अतः गन्धः अपि वक्तुं शक्यते गन्धवत्वमपि वक्तुं शक्यते तत्र बाधकः भावः। तत्र क्षितिर्गन्धहेतुः नानारूपवती मता षड्विधस्तु रसस्तत्र गन्धस्तु द्विविधो मतः स्पर्शस्तस्यास्तु विज्ञेयो ह्यनुष्णासीतपाकजः। तत्र क्षितिः गन्धहेतुः इत्युक्तं नानारूपवती मता इदानीं पश्यामः। षड्विधस्तु रसस्तत्र अस्माभिः दृष्टमेव सङ्ग्रहरूपेण तत्र गन्धः तु द्विविधो मतः यद्यपि द्विविधः उक्तः द्विविधः नास्ति इति ग्रन्थकारः पुनः वदति। स्पर्शः तस्यास्तु विज्ञेयः तस्याः स्पर्शः अनुष्ण आसीत् पाकजः पाकेन जायते स्पर्शः एवं नाना इति नानारूपवती शुक्ल यदा नानारूपम् इत्युक्ते किं भवेत् इत्युक्ते वदति शुक्लनीलादिभेदेन शुक्लनील पीत शुक्लनीलरक्तपीत हरितकपिसचित्रभेदात् खलु तदेव नानाजातीयं रूपं पृथिव्यामेव वर्तते एतत् सप्तविधरूपं पृथिव्यामेव वर्तते। जलादौ तु अभास्वरशुक्लरूपं तेजसि भास्वरशुक्लरूपं तत्र तु केवलं तदपि शुक्लरूपम् अभास्वरं भास्वरं वर्तते यत् शुक्लरूपं पृथिव्यां वर्तते तादृशरूपं नास्ति। अतः न तु जलादौ तत्र शुक्लस्यैव सत्त्वात् पृथिव्यां तु एकस्मिन्नपि धर्मणि पाकवशेन नानारूपसम्भवात् पृथिव्याम् एकस्मिन्नेव धर्मिणि यदि घटः स्वीकुर्मः एकस्मिन्नेव धर्मिणि यदि स्वीकुर्मः पाकवशेन यदि पाकः भवति चेत् यदि प्रथमं श्यामरूपेण घटः वर्तते अग्नौ तापानन्तरं तत् रक्तघटरूपेण परिवर्तते खलु रक्तरूपं परिवर्तनं भवति खलु अतः पाकवशेन नानारूपं
यद्घटं श्यामवर्णम् आसीत् तदेव इदानीं रक्तरूपेण परिवर्तनम् आसीत्। तदैव यदाम्रफलं पक्वं नास्ति, यदाम्रं वर्तते फलं तत् प्रथमं हरितवर्णं भवति, यदा पक्वफलं भवति पीतवर्णः इति भवति, वर्णः परिवर्तनं भवति। तदेव अत्र नानारूपम् एकस्मिन्नेव तत्र फलमपि वर्तते, एक एव फलं रूपद्वयरूपेण तत्र परिवर्तनम् आसीत्। तदेव एक एव घटः श्यामरूपघटः रक्तरूपेण तत्र परिवर्तनम् आसीत्। तत्र न चेत् यत्र नानारूपं नोत्पन्नं तत्र अव्याप्तिः इति उच्यते। भवतु पटे तु नानारूपं नोत्पद्यते खलु, पटे पाकः न भवति खलु, पाकेन पटः तु भस्मजः सञ्जातं भवति, पट एव न दृश्यते खलु। तत्र पटे अव्याप्तिः खलु भवतां लक्षणम् इत्युक्ते तदा वदति रूपद्वयवद्वृत्तिद्रव्यत्वव्याप्य जातिमत्वस्य विवक्षितत्वात्। रूपद्वयवद्वृत्ति यदि घटः इति पक्वघटः इति वयं स्वीकुर्मः, कुत्र अधिकरणे स्वीकुर्मः इति चिन्तयामः। या पक्वफलम् इति वयं स्वीकुर्मः अधिकरणे, तत्र रूपद्वयवद्वृत्ति वर्तते खलु साध्यं, तत्र वर्तते रूपद्वयवद्वृत्ति। यतः प्रथमं श्यामघटः रक्तवर्णेन परिवर्तितम्, प्रथमं हरितवर्णं फलं पीतरूपेण सम्भूतम्। अतः रूपद्वयवद्वृत्ति, यत्र रूपद्वयवद्वृत्तिः वर्तते तादृशद्रव्यत्वव्याप्य जातिमत्वमेव अत्र लक्षणम्। इदानीं प्रथमम् अस्माभिः गन्धवत्वं पृथिव्याः लक्षणम् उक्तम्, द्वितीयम् अस्माभिः गन्धसमवायिहेतुत्वं पृथिव्याः लक्षणम् उक्तम्। इदानीं तृतीयलक्षणं किमुक्तं, रूपद्वयवद्वृत्तिद्रव्यत्वव्याप्य जातिमत्वं पृथिव्याः लक्षणम्। एवमपि वक्तुं शक्यते, अन्यथा रूपनासवद्वृत्तिद्वयवद्रव्यत्वव्याप्य जातिमत्वस्य वा वाच्यत्वात्। अन्यथा रूपद्वयवद्वृत्ति यदि वक्तुं नेच्छते चेत् न कापि भावः। तत्र किं कर्तुं शक्यते, रूपनासवद्वृत्ति, प्रथमरूपस्य नाशः स्यात् खलु, द्वितीयरूपः उत्पन्नः खलु, अतः रूपनासवद्वृत्ति। पटे रूपनाशमपि न भवति, पटे तु रूपनाशम् इत्यत् अस्ति चेत् पटे एव नास्ति, अतः पटे रूपनाशः भवति वा, रूपद्वयं भवति वा, न भवति। अतः तत्र अतिव्याप्तिवारणाय ये लक्षणद्वयम् अत्र उक्तं, रूपनाशवद्वृत्तिद्रव्यत्वव्याप्य, रूपनाशवद्वृत्ति इति साध्येन स्वीकुर्मः। तत्र अधिकरणरूपेण किं भवति, फलं वा घटः वा किमपि स्वीकर्तुं शक्यते। तत्र द्रव्यत्वव्याप्य जातिमत्वस्य वा वाच्यत्वात्। इदानीं गन्धवत्वं पृथिव्याः लक्षणं, गन्धसमवायिहेतुत्वं पृथिव्याः लक्षणं, गन्धसमवायिकारणत्वं हेतुत्वं किमपि वक्तुं शक्यते। अथवा रूपद्वयवद्वृत्तिद्रव्यत्वव्याप्य जातिमत्वं पृथिव्याः लक्षणं, रूपनासवद्वृत्तिद्रव्यत्वव्याप्य जातिमत्वस्य जातिमत्वं पृथिव्याः लक्षणं। पञ्चलक्षणानि एतावत्पर्यन्तं वर्तन्ते। इतः परम् अतिलक्षणानि भवितुम् अर्हन्ति। लक्षणानाम् एतावदेव करणीयम् इति सङ्ख्यानियमः किञ्चिदपि नास्ति, निर्बन्धः किञ्चिदपि नास्ति। अत्र षड्विधः इति रसः षड्विधः इति उक्तं खलु, मधुरादिभेदेन, मधुराम्ललवणकटु कषायतिक्तभेदात् उक्तं खलु। षड्विधः रसः पृथिव्यामेव वर्तते, एतत् अस्माभिः पठितमेव। जले मधुर एव, आम्लभक्षणानन्तरम् उदकं स्वीक्रियते चेत् तदुदकं मधुरं दृश्यते, तदेव जलस्य रसः इति स्वीकृतम् आसीत् अस्माभिः। अतः षड्विधः रसः पृथिव्यामेव वर्तते, रसः पृथिव्यामेव वर्तते। पृथिव्यां षड्विधः रसः, जले एव रसः मधुररसः, अन्यत्र कुत्रापि रसः नास्ति। अतः अत्रापि अस्माकं अतिव्याप्तिः अव्याप्तिः सर्वं भवितुम् अर्हति खलु। पूर्ववत्
रसद्वयवद्वृत्तिद्रव्यत्वव्याप्य जातिमत्वं लक्षणार्थः अवसेय। यदा फलं स्वीकृतं खलु आम्रफलम्, यदि आम्रफलम् अस्ति, आम्रफलं प्रथमं यदा न पक्वः भवति आम्रफले आम्लरसमेव अस्माभिः अनुभूयते। यदा आम्रफलं पक्वं भवति तदा वर्णमपि परिवर्तनं भवति, रसः अपि परिवर्तनं भवति खलु, मधुररूपेण वर्तते खलु, मधुररसं तत्र प्रतीयते खलु। अतः तादृशे स्थाने लक्षणं किं करणीयं? यदा अस्माभिः रूपद्वयवद्वृत्ति स्वीकृतं, रूपनासवद्वृत्तिद्रव्यत्वव्याप्तित्वं स्वीकृतं, तदेव अत्रापि रसद्वयवद्वृत्तिद्रव्यत्वव्याप्य जातिमत्वं स्वीकर्तुं शक्यते। अत्रापि रसनासवद्वृत्तिद्रव्यत्वव्याप्य जातिमत्वमपि स्वीकर्तुं शक्यते। पञ्च अथ च सप्तलक्षणानि एतावत्पर्यन्तं सम्भूतानि। तदनन्तरं द्विविधः इति वस्तुस्थितिमात्रं गन्धविषये द्विविधः इति वस्तुस्थितिमात्रं केवलं वक्ष्यते वस्तु दुर्गन्धः अपि वर्तते, सुगन्धः अपि वर्तते इति। गन्धः द्विविधम् इति नास्ति, न तु द्विविधगन्धवत्वं लक्षणम्। अतः द्विविधगन्धवत्वं पृथिव्याः लक्षणम् इति वक्तुं न शक्यते। न तु द्विविधगन्धवत्वं लक्षणं, द्विविधत्वस्य व्यर्थत्वात्। तत्र द्विविधं वक्तुमेव नावश्यकं, यथा गन्धः इत्युक्ते तदेव अलं भवति। द्वैविध्यं च, द्वैविध्यं यदा औपाधिकभेदेन दिशि काले सर्वं स्वीकृतं खलु, तदेव अत्रापि द्वैविध्यं सौरभम् असौरभम् इति स्वीकर्तुं शक्यते खलु। स्पर्शः इति पृथिव्यां स्पर्शः इत्युक्ते तस्याः पृथिव्याः अनुष्णशीतस्पर्शवत्वं, पृथिव्याः अनुष्णशीतस्पर्शवत्वम् इत्युक्तं खलु। वायुवपि वर्तते, वायुवपि एतदेव वर्तते खलु। अतः अतिव्याप्तिः खलु इत्युक्ते न तत्र अपाकजम् अनुष्णाशीतस्पर्शः, अत्र तु पाकजम् अनुष्णाशीतस्पर्शः इति स्पष्टरूपया अनुष्णाशीतस्पर्शपाकजम् इत्यपि उक्तं ग्रन्थकारेण। इत्थञ्च पृथिव्याः स्पर्शः अनुष्णशीतः इति ज्ञापनार्थं तदुक्तं। पाकजस्पर्शवत्वमात्रं तु लक्षणं, पाकजस्पर्शवत्वं पृथिव्याः लक्षणम्। पाकजेन स्पर्शवत्वं पृथिवीं विहाय कुत्रापि नास्ति, पाकजेन तु पृथिव्यामेव भवति। अतः पृथिव्याः लक्षणे एतदपि सङ्गच्छति, पाकजस्पर्शवत्वम् इति। अष्टमः लक्षणः, तत्र अष्टमं लक्षणम् उत्पन्नम्। अधिकस्य वैयर्थ्यात्, अत्र अधिकं किञ्चित् वक्तुम् आवश्यकता नास्ति। यद्यपि पाकजस्पर्शः पटादौ नास्ति, पाकजस्पर्शः पटे तु किञ्चिदपि न भवति, पटे तु रूपपरिवर्तनमपि न भवति, तत्र रसमपि नास्ति, रसपरिवर्तनमपि न भवति। तत्र एवं तत्र स्पर्शवत्वमपि पटे पाकजस्पर्शः इति वर्तते वा इत्युक्ते नास्ति, यतः पटे पाकमेव न भवति। पाकेन तु पटः भस्म एव भवति, पटः एव न वर्तते। अतः तत्र न भवति खलु लक्षणं पदं पाकवत्तु, पाकजस्पर्शवत्वं पृथिव्याः लक्षणम् इत्युक्ते पटः अपि पृथिवी एव खलु, तत्र नास्ति खलु इत्युक्ते तदा तत्रापि पाकजस्पर्शवद्वृत्तिद्रव्यत्वव्याप्य जातिमत्वमर्थं बोध्यः। तत्रापि पृथिव्याः लक्षणं किम् अभवत्? तत्र पाकजस्पर्शवद्वृत्ति द्रव्यत्वव्याप्य जातिमत्वं, तादृशद्रव्यत्वव्याप्य जातिमत्वं पृथिवीत्वं पटे अपि वर्तते खलु, अतः दोषः नास्ति इति पृथिवीत्वनिरूपणे पृथिवीत्वलक्षणकथनं। नित्या नित्या च साद्वेधा नित्या स्यादणुलक्षणा, अनित्या तु तदन्या स्यात् सैवावयवयोगिनी। सा पृथिवी नित्या अनित्या च, नित्या इति अनित्या इति च द्वेधा भवति, द्विविधं भवति। नित्या स्यात् अणुलक्षणा, नित्या भवति परमाणुस्वरूप, अणुलक्षणा भवति। अनित्या तु, अनित्यपृथिवी तु तत् अन्या स्यात्, परमाणोः भिन्ना स्यात्। सैव तत् परमाणोः भिन्नद्वेणुकादि
जणुकप्रभृति ब्रह्माण्डपर्यन्तं यत्किञ्चिदपि वर्तते सा एव कार्यपृथिवी अनित्यपृथिवी सा एव अवयवयोगिनी परमाणुषु अवयवः वर्तते तेन अवयवी भवति यदुत्पन्नं भवति अतः अनित्यपृथिवी अवयवयोगिनी अवयवेन सहितः असहिता भवति समवायसम्बन्धेन अवयवः पृथिव्यां वर्तते अवयवः अवयवेन अवयवी जायते पृथिवी नित्येति सा पृथिवी द्विविधा नित्या अनित्या चेत्येव अणुलक्षणा नाम परमाणुरूपा पृथिवी नित्या तदन्या परमाणुभिन्ना पृथिवी जणुकादि सर्व अपि अनित्यार्थं सैव सा अनित्या पृथिवी एव पृथिव्येव अवयववती इत्युक्ते पृथिवी अनित्या पृथिवी एव भवति नित्या परमाणुरूपा पृथिवी अवयवः भवति अवयवी तु अनित्या पृथिवी एव भवति इत्युक्तं पृथिवीनिरूपणम् अवशिष्टम् अग्रिमदिने पश्यामः धन्यवादाः सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत्